श्रीगणेशाय नमः। रत्नैः कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयो पदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं। जय जय करुणाब्दे श्रीमहादेव शम्भो। कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा
साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो कल्पितमासनं हिमजले स्नानं च दिव्यावरम् नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो कल्पितमासनं हिमजले स्नानं च दिव्यावरम् नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा
दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयो पदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं। जय जय करुणाब्दे श्रीमहादेव शम्भो। कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति
सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं
कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा भूतत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मम्। जय जय करुणाब्दे श्रीमहादेव शम्भो। कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा भूतत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मम्।
जय जय करुणाब्दे श्री महादेव शंभो। कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा भूतत्समस्तं मम संकल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो। आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थिति संचारः पदयो पदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मम्। जय जय करुणाब्दे श्री महादेव शंभो। कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा
साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो कल्पितमासनं हिमजले स्नानं च दिव्यावरं नानारत्नविभूषितं मृगमदा मोदाकितं चन्दनं जाति चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते रत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रं घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभिर्मृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणतिः स्तुतिर्बहुविधा हो तत्समस्तं मम सङ्कल्पेन समर्पितं तव विभो पूजां गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचरा प्राणा शरीरगृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोपदक्षणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परात्मा विहितमविहितं वा सर्वमेतत्समक्ष्मं जय जय करुणाब्दे श्रीमहादेव शम्भो।